बुध कवच परम शक्तिशाली और बुधदेव को प्रसन्न करने वाला है। बुधदेव को वाणी एवं बुद्धि के स्वामी माना गया है। बुध के मजबूत रहने से व्यक्ति अपने जीवन में यश, कीर्ति और प्रसिद्धि पाता है। बुध मनुष्य को बुद्धिमान, विद्वान या अनेक तरह के ज्ञान का जानकार बनाते हैं। किसी भी कार्य को अपनी योग्यता से करने में प्रवीण बनाते हैं और अच्छी वाणी को बोलने वाला बनाकर अपनी वाणी से अपनी ओर खींचने के गुण को उत्पन्न करने वाले होते हैं। इस तरह व्यापार में योग्य एवं कौशलता प्रदान करने वाले होते हैं। जो लोग बुधवार को बुध ग्रह कवच का जप करते हैं और बुधदेव की पूजा करते हैं, वे हर जगह विजयी होंगे। श्री गणेशाय नमः। ओम अस्य श्री बुध कवच स्तोत्र मंत्रस्य कश्यप ऋषि अनुष्टुप छन्दः बुधो देवता बुध पीडा शमनार्थं जपे विनियोगः। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः। कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा। नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः। घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम। कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः। वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः। नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः। जानुनी रोहिणेयश्च पातु जङ्घे अखिलप्रदः। पादौ मे बोधनः पातु पातु सौम्यो अखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम्। आयुरारोग्यधनधं पुत्रपौत्रप्रवर्धनम्। यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः। कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा। नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः। घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम। कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः। वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः। नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः। जानुनी रोहिणेयश्च पातु जङ्घे अखिलप्रदः। पादौ मे बोधनः पातु पातु सौम्यो अखिलं वपुः। एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम्। आयुरारोग्यधनधं पुत्रपौत्रप्रवर्धनम्।
यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनी रोहिणेयश्च पातु जङ्घे अखिलप्रदः पादौ मे बोधनः पातु सौम्यो अखिलं वपः एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यधनधं पुत्रपौत्रप्रवर्धनम् यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनी रोहिणेयश्च पातु जङ्घे अखिलप्रदः पादौ मे बोधनः पातु सौम्यो अखिलं वपः एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यधनधं पुत्रपौत्रप्रवर्धनम् यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनी रोहिणेयश्च पातु जङ्घे अखिलप्रदः पादौ मे बोधनः पातु सौम्यो अखिलं वपः एतद्धि कवचं दिव्यं
सर्वपापप्रणाशनम् सर्वरोगप्रशमनम् सर्वदुःखनिवारणम् आयुरारोग्यधनधम् पुत्रपौत्रप्रवर्धनम् यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिञ्च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनी रोहिणेयश्च पातु जङ्घे अखिलप्रदः पादौ मे बोधनः पातु पातु सौम्यो अखिलं वपः एतद्धि कवचं दिव्यं सर्वपापप्रणाशनम् सर्वरोगप्रशमनम् सर्वदुःखनिवारणम् आयुरारोग्यधनधम् पुत्रपौत्रप्रवर्धनम् यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिञ्च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनी रोहिणेयश्च पातु जङ्घे अखिलप्रदः पादौ मे बोधनः पातु पातु सौम्यो अखिलं वपः एतद्धि कवचं दिव्यं सर्वपापप्रणाशनम् सर्वरोगप्रशमनम् सर्वदुःखनिवारणम् आयुरारोग्यधनधम् पुत्रपौत्रप्रवर्धनम् यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिञ्च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनी रोहिणेयश्च
पातु जङ्गे अखिलप्रदः पादौ मे बोधनः पातु पातु सौम्यो अखिलं वपः एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यधनधं पुत्रपौत्रप्रवर्धनम् यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनी रोहिणेयश्च पातु जङ्गे अखिलप्रदः पादौ मे बोधनः पातु पातु सौम्यो अखिलं वपः एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यधनधं पुत्रपौत्रप्रवर्धनम् यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः वक्षः पातु वराङ्गश्च हृदयं रोहिणीसुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनी रोहिणेयश्च पातु जङ्गे अखिलप्रदः पादौ मे बोधनः पातु पातु सौम्यो अखिलं वपः एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यधनधं पुत्रपौत्रप्रवर्धनम् यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। बुधस्तु पुस्तकधरः कुङ्कुमस्य समुद्धृतिः पीताम्बरधरः पातु पीतमाल्यानुलेपनः कटिं च पातु मे सौम्यः शिरोदेशं बुधस्तथा नेत्रे ज्ञानमयः पातु श्रोत्रे पातु निशाप्रियः घ्राणं गन्धप्रियः पातु जिह्वां विद्याप्रदो मम कण्ठं पातु विदोः पुत्रो भुजा पुस्तकभूषणः वक्षः पातु वराङ्गश्च
हृदयं रोहणी सुतः नाभिं पातु सुराराध्यो मध्यं पातु खगेश्वरः जानुनी रोहिणेयश्च पातु जङ्गे अखिलप्रदः पादौ मे बोधनः पातु पातु सौम्यो अखिलं वपः एतद्धि कवचं दिव्यं सर्वपापप्रणाशनं सर्वरोगप्रशमनं सर्वदुःखनिवारणम् आयुरारोग्यधनधं पुत्रपौत्रप्रवर्धनम् यः पठे शृणुयाद् वापि सर्वत्र विजयी भवेत्।